श्रीमन्नारायणीयम् 66 दशकम् गोपीजनाह्लादनम् उपयातानां सुदृशां कुसुमायुधबाणपादविवशानाम् अभिवाञ्छितं विधातुं कृतमतिरपिता जगाथ वाममिव गगनगदं मुनिनिवहं श्रावयितुं जगितकुलवधूधर्मम् धर्म्यं खलु ते वचनं कर्म तु नो निर्मलस्य विश्वास्यम् आकर्ण्यते प्रतीपां वाणीमेणीदृशः परं दीना मा करुणा सिन्धो परित्यजेत्यतिचिरं विलेपुस्ता तासां जुदितैर्लभितैः करुणाकुलमानसो मुरारे त्वं ताभिः समं प्रवृत्तो यमुनापुलिनेषु काममभिरन्तुं चन्द्रकरस्यन्दलसत् सुन्दरयमुनातडान्तवीथीषु गोपीजनोत्तरीयैरापादितसंस्तरोऽन्यशीदस्त्वम् सुमधुरनर्मालबनै करसङ्ग्रहणैश्च चुम्बनोल्लासै गाढालिङ्गनसङ्गै स्वमङ्गनालोकमाकुली च कृशे वासोहरणदिने यद्वासोहरणं प्रतिश्रुतं तासां तदभिविभोरसविवशः स्वान्तानां कान्तसुभ्रुवामदधा कन्दलीदकर्मलेशं कन्दमृदुस्मेरवक्त्रपाधोजं कन्दसुदत्वां त्रिजगत् सुन्दरमुपगुह्य नन्दिता बाला वीरहेष्वङ्गारमय शृङ्गारमयश्च सङ्गमेऽपि त्वं नितरामङ्गारमय तत्र पुनः सङ्गमेऽपि चित्रमिदम् राधातुङ्गपयोधर साधुपरीरम्भलोलुपात्मानम् आराधये भवन्तं पवनपुराधीश शमय सकलगदान्। ओम नमो भगवते वासुदेवाय। श्रीकृष्ण परमात्मने नमः।